तैत्तरीयसंहितान्तर्गत कृष्णयजुर्वेदसंहिता प्रथमकाण्डप्रारम्भः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः श्रीरसादनम्। ॐ महागणपतये नमः। इषेत्वायवस्थोपायवस्थदेवो वः सविता प्रार्थयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्नियादेव भागमूर्जस्पते पयस्पते प्रजापतिरणमेवा अयक्ष्मामावस्तेन नीशतमाघशगुंसो रुद्रस्य हेतिः परिवावृणक्तु ध्रुवा अस्मिन् गोपतौ स्यात् बह्वीर्यजमानस्य पशून् पाहि।